श्रीशैलेशदियापात्रिभक्तिगुणार्णवं यतीन्द्रप्रवणं वंदे रम्यजामातरं मुनिं। श्रीमद्गीताभाष्ये त्रयोदशः अध्यायः तत्र एकविंशश्लोकादारभ्य पारायणम्। एवमन्योन्यसंसृष्टयोः प्रकृतिपुरुषयोः कार्यभेद उक्तः पुरुषस्य स्वतस्वानुभवैकसुखस्यापि वैषयिकसुखदुःखोपभोगहेतुत्वमाह। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसंगोऽस्य सदसद्यो निजन्मसु। गुणशब्दः एसिटल स्वकार्येषु औपचारिकः स्वतस्वानुभवैकसुखः पुरुषः प्रकृतिस्थः प्रकृतिसंसृष्टः प्रकृतिजान् गुणान् प्रकृतिसंसर्गोपाधिकान् सत्त्वादिगुणकार्यभूतान् सुखदुःखादीन् भुङ्क्ते अनुभवति। प्रकृतिसंसर्गहेतुमाह पूर्वपूर्व प्रकृतिपरिणामरूपदेव मनुष्यादि योनिविशेषेषु स्थितोऽयं पुरुषः तत्तद्योनिप्रयुक्तसत्त्वादिगुणमयेषु सुखदुःखादिषु सक्तः तत्तत्साधनहेतुभूतेषु पुण्यपापकर्मसु प्रवर्तते ततस्तत्पुण्यपापफलानुभवाय सदसद्योनिषु साध्वसाधुयोनिषु जायते ततश्च कर्म आरभते ततश्च जायते। यावदमानित्वादिकान् आत्मप्राप्तिसाधनभूतान् गुणान् न सेवते तावदेव संसरति। तदिदमुक्तं कारणं गुणसङ्गः अस्य सदसद्योनिजन्मसु इति। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। अस्मिन् देहे अवस्थितोऽयं पुरुषो देहप्रवृत्त्यनुगुणसङ्कल्पादिरूपेण देहस्य उपद्रष्टा अनुमन्ता च भवति तथा देहस्य भर्ता च भवति तथा देहप्रकृतिजनितदेव देहप्रवृत्तिजनितसुखदुःखयोर्भोक्ता च भवति। एवं देहनियमेन देहभरणेन देहशेषित्वेन च देहेन्द्रियमनांसि प्रति महेश्वरः भवति। तथा च वक्ष्यते शरीरं यदवाप्नोति यच्चाप्युत्क्रावतीश्वरः गृहीत्वैतानि संयाति वायुर्ना वायुर्गन्धानि वाशयात् इति। अस्मिन् देहे देहेन्द्रियमनांसि प्रति परमात्मा इति चापि उक्तः। देहे मनसि च आत्मशब्दः अनन्तरमेव प्रयुज्यते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना इति। अपि शब्दान् महेश्वरः इत्यपि उक्त इति गम्यते। पुरुषः परः अनादिमत्परम् इत्यादिना उक्तः अपरिच्छिन्नज्ञानशक्तिरयं पुरुषः अनादिप्रकृतिसम्बन्धकृतगुणसङ्गात् एतद्देहमात्रमहेश्वरो देहमात्रपरमात्मा च भवति। य एनं वेत् तिपुरुषं प्रकृतिञ्च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। येन मुक्तस्वभावं पुरुषम् उक्तस्वभावाञ्च प्रकृतिं वक्ष्यमाणस्वभावयुक्तैः सत्त्वादिभिर्गुणैः सह यो वेत्ति यथावद्विवेकेन जानाति स सर्वथा देवमनुष्यादिदेहेषु अतिमात्रक्लिष्टप्रकारेण वर्तमानोऽपि न भूयोऽभिजायते।
न भूयः प्रकृत्या संसर्गमर्हति अपरिच्छिन्नज्ञानलक्षणम् अपहतपाप्मानमात्मानं तद्देहावसानसमये प्राप्नोतीत्यर्थः ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे केचिन् निष्पन्नयोगा आत्मनि शरीरे अवस्थितं आत्मानं आत्मना मनसा ध्यानेन भक्तियोगेन पश्यन्ति अन्ये च निष्पन्नयोगाः सांख्येन योगेन ज्ञानयोगेन योगयोग्यं मनः कृत्वा आत्मानं पश्यन्ति अपरे योगादिषु आत्मावलोकनसाधनेषु अनधिकृता ये ज्ञानयोगानधिकारिणः तदधिकारिणश्च सुकरोपायसक्ताः व्यपदेश्याश्च कर्मयोगेन अन्तर्गतज्ञानेन मनसा योगयोग्यताम् आपाद्य आत्मानं पश्यन्ति अन्येत्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरा अतितरन्त्येव मृत्युं श्रुतिपरायणाः अन्ये तु कर्मयोगादिषु आत्मावलोकनसाधनेषु अनधिकृताः अन्येभ्यः तत्त्वदर्शिभ्यो ज्ञानिभ्यो श्रुत्वा कर्मयोगादिभिः आत्मानमुपासते तेऽपि आत्मदर्शनेन मृत्युमतितरन्ति ये श्रुतिपरायणाः श्रवणमात्रनिष्ठाः ते च श्रवणनिष्ठाः भूतपापाः क्रमेण कर्मयोगादिकमारभ्य अतितरन्त्येव मृत्युम् अपिशब्दाच्च पर्वभेदः अवगम्यते अथ प्रकृतिसंसृष्टस्य आत्मनो विवेकानुसन्धानप्रकारं वक्तुं सर्वं स्थावरजङ्गमञ्च सत्त्वं चिरचित् संसर्गजमा इत्याह यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतऋषभ यावत् स्थावरजङ्गमात्मना सत्त्वं जायते तावत् क्षेत्रक्षेत्रज्ञयोः इतरेतरसंयोगादेव जायते संयुक्तमेव जायते न तु इतरेतरवियुक्तमित्यर्थः सर्वं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यन्तं यः पश्यति स पश्यति एवमितरेतरयुक्तेषु सर्वेषु भूतेषु देवादिविषयविषमाकाराद् वियुक्तं तत्र तत्र तत्तद्देहेन्द्रियमनांसि प्रति परमेश्वरत्वेन स्थितमात्मानं ज्ञातृत्वेन समानाकारं तेषु देहादिषु विनश्यत्सु विनाशानर्हस्वभावेन अविनश्यन्तं यः पश्यति स पश्यति स आत्मानं यथावरवस्थितं पश्यति यस्तु देवादिविषमाकारेण आत्मानमपि विषमाकारं जन्म विनाशादियुक्तं च पश्यति स नित्यमेव संसरतीत्यभिप्रायः समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति पराङ्गतिम् सर्वत्र देवादिशरीरेषु तत्तच्छेषित्वेन आधारतया नियन्त्रितया च स्थितम् ईश्वरम् आत्मानं देवादिविषमाकारयुक्तं ज्ञानैकाकारतया समं पश्यन् आत्मना मनसा स्वम् आत्मानं न हि नस्ति रक्षति संसारान्मोचयति ततः तस्माज्ञातृतया सर्वत्र समानाकारदर्शनात्
परांगतिम याति गम्यत इति गतिः परंगंतव्यम यथावदवस्थितम् आत्मानं प्राप्नोति देवाद्याकारयुक्ततया सर्वत्र विषममात्मानं पश्यन् आत्मानं हि नस्ति भवजलधि मध्ये प्रक्षिपति प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानमकर्तारं स पश्यति सर्वाणि कर्माणि कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते इति पूर्वोक्तरीत्या प्रकृत्या क्रियमाणानि इति यः पश्यति स तथा आत्मानम् अकर्तारं ज्ञानाकारञ्च यः पश्यति तस्य प्रकृतिसंयोगः तदधिष्ठानं तज्जन्यसुखदुःखानुभवश्च कर्मरूपाज्ञानकृतानीति च यः पश्यति स आत्मानं यथावदवस्थितं पश्यति यदा पूभूतपृथग्भावमेकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा प्रकृतिपुरुषतत्त्वद्वयात्मकेषु देवादिषु सर्वेषु भूतेषु सत्सु तेषां देवत्वमनुष्यत्व ह्रस्वत्वदीर्घत्वादि पृथग्भावमेक एकस्थम् एकतत्त्वस्थं प्रकृतिस्थं यदा पश्यति न आत्मस्थं तत एव प्रकृतित एव उत्तरोत्तरपुत्रपौत्रादि भेदविस्तारञ्च यदा पश्यति तदा एव ब्रह्म सम्पद्यते अनवच्छिन्नज्ञानैकाकारमात्मानं प्राप्नोतीत्यर्थः अनादित्वान्निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते अयं परमात्मा देहान्निष्कृष्य स्वभावेन निरूपितः शरीरस्थोऽपि अनादित्वात् अनारभ्यत्वात् अव्ययः व्ययरहितः निर्गुणत्वात् सत्त्वादिगुणरहितत्वान् न करोति न लिप्यते देहस्वभावैर्न लिप्यते न बध्यते यद्यपि निर्गुणत्वान् न करोति नित्यसंयुक्तः देहस्वभावैः कथं न लिप्यते इत्यत्राह यथा सर्वगतं सौक्ष्म्यादाकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा आकाशं सर्वगतम् अपि सर्वैर्वस्तुभिः संयुक्तमपि सौक्ष्म्यात् सर्ववस्तुस्वभावैर्न लिप्यते तथा आत्मा अतिसौक्ष्म्यात् सर्वत्रदेव मनुष्यादिषु देहे अवस्थितः मनुष्यादौ देहे अवस्थितोऽपि तत्तद्देहस्वभावैः न लिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत यथा एकः आदित्यः स्वया प्रभया कृत्स्नमिदं लोकम् इमं लोकं प्रकाशयति तथा क्षेत्रमपि क्षेत्री ममेदं क्षेत्रम् ईदृशमिति कृत्स्नं बहिरन्तश्च आपादतलमस्तकं स्वकीयेन ज्ञानेन प्रकाशयति अतः प्रकाश्याल्लोकात् प्रकाशकात् प्रकाशकादित्यवत् इत्यादिवत् इति स्यात् अतः प्रकाश्यात् लोकात् प्रकाशकादित्यादिवत् वेदितृत्वेन वेद्यभूदादस्मात् क्षेत्रादत्यन्तविलक्षणः अयम् उक्तलक्षणः आत्मा इत्यर्थः क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षञ्च
ये विदुर्यान्ति ते परम। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञयोगविभागो क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। एवमुक्तेन प्रकारेण क्षेत्रक्षेत्रज्ञयोरन्तरं विशेषं विवेकविषयज्ञानाख्येन चक्षुषा ये विदुः भूतप्रकृतिमोक्षं च ते परं यान्ति निर्मुक्तबन्धं बन्धनम् आत्मानं प्राप्नुवन्ति। मोक्ष्यते अनेन इति मोक्षः अमानित्वादिकमुक्तं मोक्षसाधनमित्यर्थः। क्षेत्रक्षेत्रज्ञयोः विवेकविषयेणोक्तेन ज्ञानेन तयोः विवेकं विदित्वा भूताकारपरिणतप्रकृतिमोक्षोपायम् अनादित्वादिकं च अवगम्य ये आचरन्ति ते निर्मुक्तबन्धास्वेन रूपेणावस्थितम् अनवच्छिन्नज्ञानलक्षणमात्मानं प्राप्नुवन्ति इत्यर्थः। इति श्रीभगवद्रामानुजविरचिते श्रीमद्गीताभाष्ये त्रयोदशोऽध्यायः। श्रीमते रामानुजाय नमः। ॐ